चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि
శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం చంద్రగ్రహధ్యానశ్లోకః దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం చంద్రగ్రహధ్యానశ్లోకః దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం చంద్రగ్రహధ్యానశ్లోకః దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం చంద్రగ్రహధ్యానశ్లోకః దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం చంద్రగ్రహధ్యానశ్లోకః దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం చంద్రగ్రహధ్యానశ్లోకః దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం
क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम्
दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं
शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम् चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं
क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं चन्द्रग्रहध्यानश्लोकः दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं అమ్మ దయ ఉంటే అన్నీ ఉన్నట్టే. శ్రీ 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 లలితా త్రిపుర సుందరి పీఠం సింహాచలం.